अग्निं कातरिन्द्रगुं हवामहे कातर्मित्रा वरुणा कातरश्विनाः प्रातर्भगं पोषणं ब्रह्मणस्पतिं प्रातः सोमं मुतरुद्रगुं हुवेम कातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमदितेर्यो विधत्ता आर्द्रश्चित्यं मन्यमानस्तुरश्चिद्राज चित्यं भगं वक्षीत्याः भगप्रणेतर्भगसत्यरादो भगेमाधियमुदवदन्नः भगप्रणो जनयगोभिरश्वैर्भगप्रणृविन्द्रवन्तः स्याम उते दानि भगवन्तः स्यामोत प्रवित्व उत मध्ये अङ्ग्राः कुतोदिता मघवन् सूर्यस्य वयं देवनागुं सुमतौ स्याम भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तः स्याम तं त्वा भग सर्व इच्छो हविमिशनो भग पूरयेत भवेह समत्वरायोषचो नमन्तदधिग्रावे वसुचये पदाय अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वावाचिन आवहन्तु अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः यो मा आग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु ॐ शान्ति शान्ति शान्तिः।